श्री काशी विशालाक्षी स्तोत्रम्। व्यास उवाच। विशालाक्षी नमस्तुभ्यं परब्रह्मात्मिके शिवे, त्वमेव माता सर्वेषां ब्रह्मादीनां दिवौकसाम्। इच्छाशक्तिः क्रियाशक्तिर्ज्ञानशक्तिस्त्वमेव हि। ऋज्वी कुण्डलिनी सूक्ष्मा योगसिद्धिप्रदायिनी। स्वाहा स्वधा महाविद्या मेधा लक्ष्मीः सरस्वती। सती दाक्षायणी विद्या सर्वशक्तिमयी शिवा। अपर्णा चैकपर्णा च तथा चैकैकपाटला। उमा हैमवती चापि कल्याणी चैव मातृका। ख्यातिः प्रज्ञा महाभागा लोके गौरीति विश्रुता। गणाम्बिका महादेवी नन्दिनी जातवेदसी। सावित्री वरदा पुण्या पावनी लोकविश्रुता। आयति नियति रौद्री दुर्गा भद्रा प्रमाथिनी। कालरात्रि महामाया रेवती भूतनायिका। गौतमी कौशिकी चार्था चण्डी कात्यायनी सती। वृषध्वजा शूलधरा परमा ब्रह्मचारिणी। महेन्द्रोपेन्द्रमाता च पार्वती सिंहवाहना। एवं स्तुत्वा विशालाक्षीं दिव्यैरेतैः सुनामभिः। कृताकृत्यो भवद्व्यासो वाराणस्यां द्विजोत्तमाः। इति श्रीसौरपुराणे अष्टमोऽध्याये व्यासकृतं विशालाक्षी स्तोत्रम्।